न महोदय, अधुना पर्यन्तं न अभवत्। न भवति, अस्तु, प्रेजेण्ट् कारयामि अहं, चिन्ता मास्तु। अधुना भवति? जी महोदय। हाँ महोदय। तर्हि तत्र किमर्थं नोद्घटति? अत्र रामात् रामाभ्यां रामेभ्यः तत्सर्वं जातम्। इदानीम् इकारान्तशब्दाः अपि आगच्छन्ति न? इकारान्तशब्दाः, तेषाम् उकारान्त इकारान्त उकारान्त तेषां वचनं कथं भविष्यति वयं पश्यामः। यथा रवि अस्ति न, प्रातिपदिकं रवि, तर्हि रवये रविभ्यां रविभ्यः। मूलरूपेण केवलम् अत्र द्रष्टव्यमस्ति प्रथमा विभक्त तत्र चतुर्थी विभक्तेः एकवचने, एकवचने एव। द्विवचने तु सर्वत्र भ्यां भ्याम् अन्ते योजनीयं भवति। यत् किमपि प्रातिपदिकम् अस्ति तदेव योजयन्तु। बहुवचनेपि प्रायशः तथैव। अत्र भ्याम्, अत्र भ्यः न, बहुवचने भ्यः, द्विवचने भ्यां। परिवर्तनं केवलं त्रिषु लिङ्गेषु एकवचने भवति न, बहुवचने द्विवचने प्रायशः समानमेव। अत्र भ्यां मूल प्रातिपदिकं यद् भवति तत्र भ्यां, बहुवचने भ्यः योजयित्वा कार्यं भवति। अत्र यथा रवि रवये, कवि कवये, हरि हरये, अतिथि अतिथये। ज्ञातवन्तः यत् इकारं यदस्ति तस्य स्थाने रव अभवत्। रव मध्ये अये इति योजयामः चेत् रवये, कवये, हरये, अतिथि अतिथये, मुनि मुनये, यति यतये। एवं प्रकारेण तत्र रूपाणि भविष्यन्ति। ज्ञातवन्तः? यदि इतोपि तत्र यथा ऋषि अस्ति न, तर्हि ऋषि इत्यस्य ऋषये। रवि रवये रविभ्यां रविभ्यः, कवि कवये कविभ्यां कविभ्यः, हरि हरये हरिभ्यां हरिभ्यः, अतिथि अतिथये अतिथिभ्यां अतिथिभ्यः, यति यतये यतिभ्यां यतिभ्यः। अत्र परिवर्तनं केवलमस्ति उकारान्ते। उकारान्ते यकारान्ते यथा इकारान्ते या यकारः योजयन्ति स्म, इकारांत में हम लोग यकार जोड़ करके एक ही मात्रा लगा रहे थे। उकारांते वकारम तदस्थाने योजयामः, यथा गुरु गुरवे, भानु भानवे। एवं प्रकारेण तो गुरवे गुरुभ्यां गुरुभ्यः। तर्हि अहं नाम वदामि, भवन्तः परिवर्त्य वदिष्यन्ति त्रिषु लिङ्गेषु न। तर्हि नीलाक्षी जी। हाँ महोदय। ऋषि ऋषये ऋषिभ्यां ऋषिभ्यः। नीलम महोदय। जी। गिरि गिरिभ्यः। अत्र दोषः अस्ति, कश्चित् दोषः। गिरिये गिरिये गिरिभ्यां गिरिभ्यः नास्ति महोदय। गिरये पूर्वं वदति स्म, गिरिये। हाँ गिरये। आमां गिरये गिरिभ्यां गिरिभ्यः। आम्, शोभनम्। इदानीम् अग्रे वदिष्यति किं नाम, सीमा महोदय। आं महोदय। अत्र भवती वदतु रवि। रवि तु जातम् अस्ति एव न, अग्नि वदतु, अग्नि। अग्नये
अग्निभ्याम् अग्निभ्यः अग्ने अग्निभ्याम अग्निभ्यः अग्रे वदिष्यति अ, नीरज महोदय व्याधि जी गुरुजी। व्याधि व्याधि व्याध्ये व्याधिभ्यां व्याधिभ्य पुनः एकवारं चिन्तयतु किं भविष्यति व्याध्ये व्याध्ये व्याधिभ्यां व्याधियेन धिये कथं व्याधिभ्य धिये कथं भविष्यति एतत् शुद्धं कृत्वा वदतु एस् लक्ष्मी महोदय शुद्धं कृत्वा वदतु व्याधिभ्यां व्याधिभ्यः आम् शोभनं व्याधये व्याधियेन व्याधये न व्याधये आम् शोभनम् अग्रे वदिष्यति मणि इत्यस्य अर्चना महोदय मणिये मणिभ्यां मणिभ्यः पुनः वदतु एकवारम् मणिये मणिभ्यां मणिभ्यः मणये मणिभ्यां मणिभ्यः आम् शोभनम् अग्रे वयम् उकारान्त मध्ये आगच्छामः न यथा तत्र अत्र वाक्यं दत्तमस्ति गुरु न गुरुशब्दरूप तर्हि एतस्य रूपं कथं चलति गुरवे गुरुभ्यां गुरुभ्यः न गुरवे गुरुभ्यां गुरुभ्यः तर्हि तथैव भानु इत्यस्य वदिष्यति एकनिमेष नाम अहं पश्यामि कः नोक्तवान् अथवा उक्तवती पूजा जी भवती वदतु पानवे पानुभ्यां पानुभ्यः शोभनं दीप साह महोदय भवान् वदतु प्रभु प्रभवे प्रभुभ्यां प्रभुभ्यः प्रभवे प्रभुभ्यां प्रभुभ्यः शोभनम् एवमेव तत्र अत्र वाक्यानि भविष्यन्ति अब अग्रे वयं चलामः सत्रिप्रत्ययस्य प्रयोगः कथं भवति तस्मिन् विषये जानीमः क्रियायाः निरन्तरतां दर्शयितुं धातुना सह सत्रिप्रत्ययस्य प्रयोगः क्रियते नाम धातुः यदा कंटिन्यूअस् टेन्स मध्ये भवति न अत्र आंग्ले पठन्ति कंटिन्यूअस् टेन्स तर्हि प्रेजेंट कंटिन्यूअस् टेन्स पास्ट कंटिन्यूअस् टेन्स इतोपि फ्यूचर कंटिन्यूअस् टेन्स कंटिन्यूअस् इत्युक्ते निरन्तरता सः गच्छति मूलरूपेण वह जा रहा है इति अनुवादं न बहवः वदन्ति न भावानुसारं तत्र अनुवादः भवति वह जा रहा है किन्तु तद् मूलरूपेण व्याकरणदृष्ट्या पश्यामः तदा तत् सत्यं नास्ति तत् शुद्धं नास्ति तन्निमित्तमेव अत्र सत्रिप्रत्ययस्य प्रयोगः भवति परस्मैपदी धातुभ्यः सत्रिप्रत्ययः युज्यते यथा पठ धातुः परस्मैपदी अस्ति अतः तेन सह सत्रिप्रत्ययः योजनीयः नाम एकः नियमः अस्ति यत्र परस्मैपदी धातवः भवन्ति तत्रैव सत्रिप्रत्ययस्य प्रयोगः भवति धातुना सह सत्रिप्रत्ययस्य योजनेन केवलम् अत् इति अवशिष्यते अन्ते अत् इति अवशिष्टं भवति अत् किन्तु अत्र त्रिषु लिङ्गेषु परिवर्तनं भवति न यथा पश्यन्तु पठ सत्रि पठ धातुः अस्ति तदनन्तरं सत्रि प्रत्ययः तर्हि अत्र भवति पठ सत्रि प्रत्ययस्य स्थाने मन्ये लशक्व सद्ध्यते लशक्व तद्धिते इति सूत्रेण शकारस्य तथा च किमपि अन्यं ऋकारान्तस्य अपि केन सूत्रेण भविष्यति लोप द्रष्टव्यं भविष्यति तत् इदानीं व्याकरणविषयः नास्ति केवलं जानन्तु यत्
षकारस्य तदनन्तरं ऋकारस्य लोपः इति संज्ञा तदनन्तरं तस्य लोपः इत्यनेन सूत्रेण लोपः अवशिष्टं किम् अभवत् अत् तर्हि पठ अत् पठत इति मूलशब्दः निर्मितः पठत् इति मूलशब्दः किन्तु त्रिषु लिङ्गेषु प्रयोगः कथं विशेषणत्वात् अस्य रूपाणि त्रिषु लिङ्गेषु त्रिषु वचनेषु सर्वासु विभक्तिषु च भवन्ति कथम् इदानीं वयम् अग्रे पश्यामः अतः प्रथमा विभक्तौ एकवचने पुल्लिङ्गे पठन् स्त्रीलिङ्गे पठन्ति नपुंसकलिङ्गे पठत् च रूपं भवति नाम प्रथमा विभक्तौ एकवचने अत्र पुल्लिङ्गे पठन् स्त्रीलिङ्गे पठन्ति नपुंसकलिङ्गे पठत् एतानि रूपाणि भवन्ति तर्हि पुल्लिङ्गे पठन् नाम अत्र अन् इति एवं चिन्तयन्तु पुल्लिङ्गे यथा पठन् गच्छन् खादन् पिबन् हसन् ब्रुवन् न तत्र एकः श्लोकः अपि अस्ति खादन् न गच्छामि पिबन् न जल्पे एवं कृत्वा तर्हि तत्र सत्रिप्रत्ययस्य नाम प्रयोगं कृत्वा श्लोकः सः श्लोकः निर्मितः अस्ति श्लोकः किं सुभाषितः अस्ति खादन् न गच्छामि न गतं न शोचामि कृतं न मन्ये खादन् न गच्छामि हसन् न जल्पे द्वाभ्यां तृतीयो न भवामि राजन् किं कारणात् भोज भवामि मूर्खः तत्र राजा राज्ञः भोजस्य सभायां अत्र अयं श्लोकः प्रयुक्तः अस्ति अर्थस्य आवश्यकता नास्ति केवलम् अत्र जानन्तु अस्मिन् श्लोके सत्रिप्रत्ययस्य प्रयोगः कृतः अस्ति प्रथमा विभक्तौ त्रिषु लिङ्गेषु त्रिषु वचनेषु च रूपाणि लिङ्गं वचनं न तर्हि पुल्लिङ्गे यथा पठन् पठन् पठन्तौ पठन्तः स्त्रीलिङ्गे किमस्ति पठन्ति इत्युक्ते अत्र रूपं चलिष्यति कीदृशं यथा तत्र हलन्तरूपाणि हलन्त नाम नकारान्त पुल्लिङ्गशब्दस्य यथा चलति यथा राजन् राजन् राजानौ राजानः तर्हि पठन् अस्ति तर्हि तत्थानुगुणं पठन् पठन्तौ पठन्तः स्त्रीलिङ्गे पठन्ति अस्ति अतः पठन्ति यथा नदी नद्यौ नद्यः तर्हि पठन्ति पठन्त्यौ पठन्त्यः नपुंसकलिङ्गे तु पठत् इति एव भवति यत् मूलं यदस्ति न तर्हि एतस्मिन् किञ्चित् यथा वयं पठितवन्तः फलम् इत्यस्य स्थाने किञ्चित् भिन्नं रूपं चलति पठत् पठति पठन्ति अब अधुना पश्यन्तु यदि तत्र वाक्यं भविष्यति सत्रिप्रत्ययस्य नपुंसकलिङ्गे सत्रिप्रत्ययस्य उदाहरणम् अस्ति पठन्तः पठन्त्यः पठन्ति इतोपि पठन्तौ बहवः किं ज्ञास्यन्ति चिन्तयन्ति नाम यदि तावत् सम्यक् अध्ययनं नास्ति तदा पठन्ति इति तु सामान्यमेव न भविष्यति पठन्त्यौ न तदा समस्या भवितुं शक्नोति तस्मिन् समये न तर्हि कोऽपि पठन्तः करिष्यन्ति केऽपि पठन्त्यः एवं पठन्ति तु न केऽपि करिष्यन्ति सत्प्रत्ययस्य यतो हि तत्र न केऽपि इत्युक्ते ये पठितवन्तः ते एव करिष्यन्ति एवं नास्ति सर्वे न करिष्यन्ति केचन तुक्काधारिणः अपि भवन्ति न छात्रः पठन् लिखति पठन् इत्युक्ते पठन् काले लिखति न बालः लिखन् शृणोति लिखति अपि शृणोति अपि न बालः लिखति शृणोति यथा एतस्य नाम एकं तु वाक्यं भवति त्वप्रत्ययस्य प्रयोगः यथा लिखित्वा शृणोति तदा एकं कार्यं समापयति तदनन्तरं द्वितीयस्य कार्यस्य आरम्भं करोति किन्तु अत्र किमस्ति
द्वयमपि कार्यं तस्मिन्नेव काले समानकाले भवति, तस्मादेव अत्र कण्टिन्यूस् टेन्स् भवति न। यथा खादन् न गच्छामि, खादन खाते हुए नहीं जाता हूं ना। हसन्न जल्पे, हंसते हुए बातचीत, खादन न गच्छामि हसन्न जल्पे, हंसते हुए बातचीत नहीं करता हूं। एवं प्रकारेण शिशुः हसन् क्रीडति, शिशुः हसन् हंसते हुए खेलता है। बालः लिखन् शृणोति, बालक लिखते हुए सुनता है, सुन भी रहा है, लिख रहा भी रहा है और सुन भी रहा है। छात्रः पठन् लिखति, जैसे यथा वदन्ति जनाः किं छात्रः लिखति, यदि अत्र एकम् इतोपि भवति, बहवः वदन्ति वह लिख रहा है, छात्रः लिखति वह लिख रहा है, किन्तु लिख रहा है इत्युक्ते तत्र तत्र भविष्यति छात्रः लिखन् अस्ति, अस्ति अभवत् क्रिया है, किम् अस्ति लिखन् इत्युक्ते नाम लिखन् अभवत् शत्रुवृत्ते, छात्रः लिखन् अस्ति, वह लिख रहा है, सः लिखन् अस्ति। ज्ञातवन्तः सर्वेपि? तर्हि एकमेकं वयं वाक्यं वदामः। अत्र ये वक्तुम् इच्छन्ति अत्र लिखितमस्ति वाक्यम्, अन्यथा स्वयमेव स्वमनसापि वक्तुं शक्नुवन्ति, यथा भवताम् इच्छा। तर्हि कः कः वक्तुम् इच्छति स्वयमेव आरम्भे हस्तम् उत्थापयेत्। नाम वक्तव्यं भविष्यति मन्ये। पूजा सियोल जी वदतु। पश्य वदति, बालकौ पश्यन्। हरि ओम। पश्य न भवति, पश्यतु लोट् लकारे भवति, पश्य न। पश्यतु पश्यतां पश्यन्तु, पश्य पश्यतं पश्यत्, पश्यानि पश्याव पश्याम। अत्र पश्य न मध्यमपुरुषे एकवचने, अत्र दृश् धातोः तत्र रूपं चलति पश्यन् न, पश्य स्थाने पश्यन्। छात्रः पश्यन्, वदतु वाक्यं वदतु। छात्रः पश्यन् वदति, छात्रौ पश्यन्तौ वदतः। महोदय वदतः भविष्यति द्विवचने तो। छात्राः पश्यन्तः वदन्ति। छात्राः पश्यन्तः वदन्ति, छात्राः पश्यन्तः वदन्ति। अस्तु, छात्राः पश्यन्तः वदन्ति। अग्रे एस् लक्ष्मी महोदय। बालः लिखन् शृणोति, बालौ लिखन्तौ शृणुतः, बालाः लिखन्तः शृण्वन्ति। अर्चना महोदय। बालः गच्छन् रुदति, बालौ। हरि ओम्। अत्र रुद धातोः रूपं किञ्चित् भिन्नरूपेण चलति। रुदति न, इदानीमपि परिष्कारः करणीयः। कः वदिष्यति, कः जानाति? तत्र वाक्यं चलति रोदिति, रोदिति। तत्र रुदति न भवति, रोदिति, रुदितः रुदन्ति, रोदिति रुदितः। आम्। बालः गच्छन् रोदिति, बालौ गच्छतौ रुदितः। गच्छन् तर्हि गच्छतौ कथं भविष्यति? गच्छन्तौ। आम्। बालौ गच्छन्तौ रुदितः,
बालाः गच्छन्तः रुदन्ति। शोभनम् उत्तमं। नीलाक्षी जी भवती वदतु। अहं चिन्तयन् वदामि। आं चिन्तयन्तौ वदावः। वयं चिन्तयन्तः वदामः। आं शोभनं। नीलं महोदय। सः क्रीडन् पठति, तौ क्रीडन्तौ पठतः, ते क्रीडन्तः पठन्ति। भवती एकं वाक्यं स्वयमेव निर्मीय वदतु अत्र। अस्तु महोदय। छात्रः हसन् पठति। वाह। छात्रौ अत्र पठन् तस्मिन्नेव स्थाने कृतवती परिवर्तनं। किञ्चित् चलतु, समस्या नास्ति, वदतु। छात्रः हसन् पठति। अग्रे छात्र पढ़ते हुए क्या करता है? पढ़ते हुए किमपि करोति। छात्रः पठन् क्रीडति। अस्तु। छात्रौ पठन्तु क्रीडतः, छात्राः पठन्तः क्रीडन्ति। अत्र नाम क्रियापदानि बहूनि सन्ति न? तर्हि यथा स्मरति, चिन्तयति, गच्छति तु गच्छति, लिखति, शृणोति, क्रीडति, पठति, हसति, गायति, एतावतानि तु अत्र दत्तानि एव सन्ति। छात्रः खादन् उपविशति। उपविशतः। छात्राः खादन्तः उपविशन्ति। आम् अस्तु। अग्रे वदिष्यति स्मिता महोदय। आं महोदयः। अत्र मयूरः अपि अस्ति। मयूरः नृत्यं चलति। आम्। मयूरः नृत्यं चलति। मयूरौ नृत्यन्तौ चलतः। मयूराः नृत्यन्तः चलन्ति। आम् शोभनम् उत्तमम्। इदानीं वदिष्यति धनराज महोदय। तो इसे मैं ऐसा बता दूं। हाँ, इसी में से बता दीजिए। नाम ये ज्येष्ठाः सन्ति, प्रायशः ये पठन्ति, पाठयन्ति, अथवा तेभ्यः इयं व्यवस्था अस्ति यत् ते नवीनं वदन्तु। अन्ये तु यत् आरम्भकाले यत् एतदपि वक्तुं शक्नुवन्ति, यदि इच्छा अस्ति वक्तुं शक्नुवन्ति चेत् नवीनं वदन्तु, अन्यथा एतदेव वदन्तु। एषः वदन् हस्ति, एतौ वदन्तौ हसतः, एते वदन्तः हसन्ति। अस्तु, वयम् अग्रे चलामः। नियमः कः अस्ति अत्र? ति प्रत्ययतः पूर्वं ह्रस्वः अकारः अस्ति चेत् स्त्रीलिङ्गे नकारः नुम् करणीयः। ध्यानेन शृण्वन्तु, पश्यन्तु। ति प्रत्ययतः पूर्वं ह्रस्व अकारः अस्ति। ति इत्युक्ते यथा पठ धातुः अस्ति, ति प्रत्यय मन्ये तिप् भवति खलु। तिप् प्रत्ययतः पूर्वं ह्रस्व अकारः अस्ति, अतः नकारः करणीयः। पठति, अत्र पठ धातुः अस्ति, अत्र तिप् प्रत्यय भवति, तदा अत्र तितः पूर्वम् अकारः अस्ति। कीदृशः अकारः? ह्रस्व अकारः। तिप् प्रत्ययतः पूर्वं यदि ह्रस्व अकारः भवति तदा स्त्रीलिङ्गे, कुत्र? स्त्रीलिङ्गे नकारः करणीयः। नकारः इत्युक्ते नुम्। तर्हि यत्र नकारः तस्मादेव भवति, अतः पठन्ति इति भवति। नकारः भवत्, तदनन्तरम् इकारस्थाने आदेशः अभवत्, अतः ईकारान्तः अथवा ईकारान्त। द्वितीयम्, अन्यः कोऽपि स्वरः अस्ति चेत् आ इ उ ओ इत्यादयः, तदा नकारः नुम् न करणीयः भवति। यथा करोति न,
तर्हि करोति इति भवति तिप् प्रत्ययतः पूर्वं ह्रस्वः अकारः नास्ति, अतः नकारः न करणीयः भवति। तदा किं भविष्यति? कुर्वति। तत्र पठन्ति, पचन्ति, दिव्यन्ति पठितवन्तः खलु वा न? केऽपि स्त्रीलिङ्गे प्रत्यये तत्र भवति। मन्ये सम्भवतः गीप् प्रत्यये अस्ति। इदानीम् अहं पूर्णं न स्मरामि सूत्रं। ऋन्नेभ्यो गीप् उगितश्च, तदनन्तरम् उगितन्तात् प्रत्ययात् स्त्रियां गीप् स्यात्, भवति, भवन्ति, पचन्ति, दिव्यन्ति। सम्भवतः उगितश्च सूत्रेण इदानीं पूर्णतया इदानीमपि सन्तुष्टः नास्मि, यतोहि बहुकालात् पठितवान् पूर्वं, बहुकालात् पूर्वमेव। तर्हि किन्तु पठन्ति, यदि अकारः अस्ति ह्रस्वकारः चेत् पठन्ति, आकारः, इकारः, उकारः इत्यादयः सन्ति चेत् न भवति, नकारः न भवति। तः कुर्वति स्त्रीबोधकः यत्र ईकारान्तः अस्ति न, अत्र गीप् प्रत्ययः मन्ये भवति। पठन्ति अथवा कुर्वति, तत्र भवतु, अहं श्वः वदिष्यामि किं सूत्रम् अत्र अस्ति तस्मिन् विषये। यदि ह्रस्व आकारः नास्ति तदा किं भवति? तदा तत्र नकारः न करणीयः भवति। तत्र मन्ये उगिदन्तात् प्रातिपदिका स्त्रियां गीप् स्यात्। भवति, भवन्ति, पचन्ति, दिव्यन्ति। तर्हि 4 1 5 भवति ऋन्नेभ्यो गीप्, तदनन्तरम् उगितश्च। गीप् प्रत्ययः अत्र अस्ति, स्त्रीबोधकः गीप् प्रत्ययः। तर्हि पठन्ति, कुत्र गतं कर्सर् मम? पठन्ति, अत्र कुर्वति, अत्रापि गीप् प्रत्ययः एव, किन्तु नुम् नास्ति। छात्रा पठन्ति, लिखति। पठन्ति इत्युक्ते पठनकाले, बाला लिखन्ति, शृणोति, कन्या हसन्ति, क्रीडति। हसन समये हसति, क्रीडति, न? हसति, क्रीडति च, कन्या हसन्ति, क्रीडति, सा क्रीडन्ति, पठति, एषा वदन्ति, हसति, भवती हसन्ति, गायति। अब इदानीं रूपं कथं चलति? यथा नदी, नद्यौ, नद्यः। तर्हि पठन्ति, पठन्त्यौ, पठन्त्यः, लिखन्ति, लिखन्त्यौ, लिखन्त्यः, हसन्ति, हसन्त्यौ, हसन्त्यः, गायन्ति, गायन्त्यौ, गायन्त्यः, न? एवमेव चलति अत्र रूपं। चिन्तयन्ति, चिन्तयन्त्यौ, चिन्तयन्त्यः, स्मरन्ति, स्मरन्त्यौ, स्मरन्त्यः। तर्हि एकमेकं वाक्यं वयं वदामः। तर्हि नीलाक्षी जी। क्षम्यतां महोदय, इति यहाँ छात्रा पठन्ति लिखति मतलब पढ़ते हुए लिखती है या पढ़ते पढ़ते लिखती हैं, दोनों सम्यक अर्थ रहेंगे महोदय? अत्र नाम पठन काले इत्युक्ते पढ़ भी रही है और लिख भी रही है तस्मिन्नेव समये। कण्टिन्यूअस् टेन्स् अस्ति। यथा साधारणं वाक्यं पश्यामः तदा छात्रः पठन्ति अस्ति, छात्रा पठन्ति अस्ति, छात्रा पढ़ रही है। अत्र पठन्ति लिखति, तर्हि पठन्ति पढ़ रही, लिख रही है इति सम्यक् नास्ति न, पढ़ते हुए लिख रही है, एवं कर्तुं शक्नुमः।
पढ़ते स्पष्टं हुए महोदय, धन्यवादः। लिखती है। अर्चना महोदय। सा चलन्ती वदतु वदतु। आं महोदय। सा चलन्ती पतति, ते चलन्त्यौ पततः, ताः चलन्त्यः पतन्ति। अर्चना महोदय वदतु। शोभनम्, उत्तमम्। महिला गायन्ती नृत्यति, महिले गायन्त्यौ नृत्यतः, महिलाः गायन्त्यः नृत्यन्ति। नीलम महोदय। नीलम महोदय वदतु। अहं लिखन्ति स्मरामि, अहं स्मरावः, वयं लिख्य स्मरामः। वयं लिखन्त्यः स्मरामः। अस्तु। आं महोदय। इदानीं नीरज महोदय भवती वदतु। जी गुरुजी, बनाया है मैंने। रमा गायन्ती नृत्यति, रमे गायन्त्यो नृत्यत, रमा गायन्त्यः नृत्यन्ति। आम्, शोभनम्, उत्तमं निर्मितवती भवती तु। हाँ जी, धन्यवाद गुरुजी। दीप शाह महोदय। दीप शाह महोदय, ब्रह्मपाल महोदय। मम ध्वनिः न गच्छति अथवा भवतां न आगच्छति? सा पठन्ति सुधाखण्डं क्षिपति, ते पठन्तौ पठन्त्यौ क्षिपितः, ताः पठन्त्यः सुधाखण्डं सुधाखण्डं क्षिपन्ति। क्षिपन्ति। आम्, सुधाखण्डः अस्ति चेत् तत्र तु तथैव भविष्यति। द्वितीया विभक्ति एकवचने एकं क्षिपति चेत्। अस्तु, शोभनम्। अग्रे वदिष्यति पूजा महोदय। महोदय, दो होंगे तो दो सुधाखंड फेंकेंगे ना? न, यदि द्वौ अपि मिलित्वा तत्र क्षिपतः तर्हि तु सुधाखण्डमेव। भिन्नं भिन्नं कुर्वतः तदा तु सुधाखण्डौ। हाँ, यही मैं कहना चाह रहा था कि जब दोनों साथ में मिला के हाथ से जैसे फेंक रहे हैं तदा तु सुधाखण्डं क्षिपतः, भिन्न भिन्न रूपेण कुर्वत् भवति तदा तत्र सुधाखण्डौ। महोदय, किम? दोनों प्रयोग हो सकते हैं ना? हाँ, दोनों प्रयोग हो सकते हैं। बहुवचन का भी प्रयोग हो सकता है। उसमें क्या भाई, एक भी जरूरी थोड़ी है कि एक छात्र है तो वह एक ही सुधाखंड को फेंके, दो फेंकेगा। हाँ, बहुत से फेंक सकता है। छात्रा लिखन्ति सुधाखण्डान् क्षिपति। यतोहि तत्र क्रिया तु कर्तुः अनुसारं क्रिया अथवा क्रियानुसारं कर्ता भवति न। अग्रे मध्ये कर्म किमस्ति, यतोहि कर्तुः प्रधानता अस्ति। कर्तृवाच्ये समस्या न भवति। कर्मवाच्ये कर्मणानुसारं तत्र कर्मणः अनुसारं भवति वाक्यम्। अत्र तु कर्तृवाच्यमस्ति, अतः समस्या नास्ति। इदानीं कः वदतु। भगिनी उपविशन्ति हसति, भगिन्ये उपविशन्त्यौ
हसतः भगिन्याः उपविशन्त्य हसन्ति। बहुत अच्छा, ऊपर नकल मार दिया लेकिन फंस गई। असम्यक अभवत् वाक्यम बहुवचने। भगिनी भगिन्यौ भगिन्यः, भगिन्याः न भवति। भगिन्याः तु पंचमी विभक्तौ षष्ठ्यां च भवति न, षष्ठी विभक्तौ च, अतः तत्र भगिन्यः इति भविष्यति। अस्तु तर्हि शान्तिमन्त्रम् उक्त्वा वयं विरमामः। तत्र मन्ये अन्तिमं स्लैड् अपि एतदेव आसीत्। एतत् पाठयित्वा एव किञ्चित् पश्यन्तु। अकारान्ते इकारान्त मध्ये दृष्टवन्तः, वयम् इकारान्त मध्ये अपि किञ्चित् पश्यामः। अरे क्षम्यतां, नपुंसकलिङ्गे यथा वाहनं गच्छत् पतति, गमनकाले यदा पतति तदा गच्छत् पतति, यतोहि वाहनमस्ति अतः अत्र क्रिया अपि नपुंसकलिङ्गवत् प्रयुक्ता। यानं पतत् नश्यति, चक्रं भ्रमत् पतति। एवमेव तर्हि एतस्य रूपं कथं, यथा पतति, पततः पतन्ति। एतत्तु मूलक्रिया अभवत्, किन्तु शत्रुप्रत्ययस्य क्रिया कथं, गच्छत् गच्छति गच्छन्ति, पतत् पतति पतन्ति, विकसत् विकसति विकसन्ति, चलत् चलति चलन्ति। हाँ, सूचना इयम् अस्ति यत् श्वः भविष्यति बौद्धिकसत्रम् अस्माकं। तर्हि कः, कोऽपि उक्तवान् एव न यत् कः किं करिष्यति। किमपि कोऽपि किमपि कार्यक्रमं कर्तुम् इच्छति अथवा न, निच्छन्ति? इच्छन्ति चेत् अद्य मां सूचयन्तु, अन्यथा तत्र अवसरः न तत्र कार्यक्रमे किं किं भवति? अब भगवतः श्रीराम अधिकृत्य अयं कार्यक्रमः भवति। श्रीराम अधिकृत्य स्तोत्राणि, गीतानि, संस्कृतभजनं यत्किमपि अस्ति तत् सर्वमपि कर्तुं शक्नोति। तर्हि इदानीं शान्तिमन्त्रम् उक्त्वा यत् किमपि अस्ति तस्मिन् विषये वार्तां करिष्यामः। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। धन्यवादः, पुनर्मिलामः, नमो नमः। इदानीं वदतु, किं पृच्छन्ती आसीत् भवती? नमो नमः।